मन्त्रयन्त्र संवरा ओम नमो भगवते महासुदर्शनाय दीप्त्रे ओम क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने महासुदर्शनाय सर्वदिक्षोपणगणाय हुम्पट ब्रह्मणे परं ज्योतिषे स्वाहा। ओम श्री कर्म मन्त्रेन्द्र औषधत्रसत्राणि संवर संवरा ओम नमो भगवते महासुदर्शनाय दीप्त्रे पराय परमपुरुषाय परमात्मने महासुदर्शनाय सर्वदिक्षोपणकराय हुम्पट ब्रह्मणे परं ज्योतिषे स्वाहा। ओम क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय पुरुषाय परमात्मने औषधत्रसत्राणि संवर संभरा ओम नमो भगवते महासुदर्शनाय दीप्त्रे ओम क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने नमो भगवते महासुदर्शनाय दीप्ते सर्वदिक्षोपणकराय हुम्पट ब्रह्मणे परं ज्योतिषे स्वाहा। महाविष्णुं जलन्तं सर्वलोकं सिंहभीषणं भद्रं मृत्युमृत्यं नमाम्यहं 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 स्वाहा। सिंहभीषणं भद्रं मृत्युमृत्यं नमाम्यहं स्वाहा। महाविष्णुं जलन्तं सर्वलोकं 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 सिंहभीषणं भद्रं मृत्युमृत्यं नमाम्यहं स्वाहा। सिंहभीषणं भद्रं मृत्युमृत्यं नमाम्यहं स्वाहा। महाविष्णुं जलन्तं सर्वतोमुखं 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 सिंहभीषणं भद्रं मृत्युमृत्यं नमाम्यहं स्वाहा। महाविष्णुं। महाविष्टं जलन्तं सर्वतोमुखं। सिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। वीरं महाविष्टं जलन्तं सर्वतोमुखं। सिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। वीरं महाविष्टं जलन्तं सर्वतोमुखं। सिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं।